37th दशकं कृष्णावतारम्। सान्द्रानन्दतनो हरे ननु पुरा दैवासुरे सङ्गरे त्वत्कृता अपि कर्मशेषवशतो ये तेन याता गतिं तेषां भूतलजन्मनां दिदिभुवां भारेण दूरार्दिता भूमिः प्राप विरिञ्चम् आश्रितपदं देवैः पुरा एव आगतैः हा हा दुर्जनभूरि भारमथितां पाथो निधौ पातुकाम् एतां पालय हन्त मे विवशतां सम्पृच्छ देवान् इमा इत्यादि प्रचुरप्रलापविवशाम् आलोक्य धातामहीं देवानां वदनानि वीक्ष्य परितो दध्यौ भवन्तं हरे ऊचे च अम्बुज भूरमून् अयि सुराः सत्यं धरित्र्या वचो ननु अवस्था भवतां च रक्षणविधौ दक्षो हि लक्ष्मीपतिः सर्वे शर्वपुरःसरा वयमितो गत्वा पयोवारिधिं नत्वा तं स्तुमहे जवात् इति ययुः साकं तवाकेतनं ते मुग्धानिलशालि दुग्धजलधेः तीरं गता सङ्गताः यावत् त्वत्पदचिन्तनैकमनसः तावत् स पाथो जभूः त्वत्वाचं हृदये निशम्य सकलान् आनन्दयन् ऊचिवान् आख्यातः परमात्मना स्वयम् अहं वाक्यं तदा कर्ण्यताम् जाने दीनदशाम् अहं दिविशदां भूमेश्च भीमैर्नृपैः तत्क्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना देवा वृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मत्सेवार्थम् इति त्वदीयवचनं पाथो जभूः ऊचिवा श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापितः स्वान्तेष्वीश गतेषु तावककृपा पीयूषतृप्तात्मसु विख्याते मथुरापुरे किल भवत् सान्निध्य पुण्योत्तरे धन्यां देवकनन्दनाम् उदवहत् राजा सशूरात्मजः उद्वाहावसितौ तदीयसहजः कंसोऽथ सम्मानया एतौ सूततया गतः पथिरथे व्योमोत्थया त्वद्गिरा अस्याः त्वाम् अतिदुष्टम् अष्टमसुतो हन्तेति हन्तेरितः सन्त्रासात् स तु हन्तुम् अन्तिकगतां तन्वीं कृपाणीम् अधात् गृह्णानः चिकुरेषु तां खलमतिः शौरेश्चिरं सान्त्वनैः नो मुञ्चन् पुनः आत्मजार्पणगिरा प्रीतोऽथ यातो गृहान् आद्यं त्वत्सहजं तथा अर्पितमपि स्नेहेन नाहल्लसौ
दुष्टानाम् अपि देवपुष्टकरुणा दृष्टा हि धीरे कदा तावत् त्वन्मनसैव नारदमुनिः प्रोचे स भोजेश्वरं यूयं ननु असुराः सुराश्च यदवो जानासि किं न प्रभो मायावी स हरिः भवद्वधकृते भावीसुरप्रार्थनात् इत्याकर्ण्य यदून् अदूधुनत् असौ शौरेश्च सूनून् अहा प्राप्ते सप्तमगर्भतामहिपतौ त्वत्प्रेरणान्मायया नीते माधवरोहिणीं त्वमपि भो सज्जित्सुखैकात्मकः देवक्या जठरं विवेशिथ विभो संस्तूयमानः सुरैः सत्वं कृष्ण विधूय रोगपटलीं भक्तिं परां देहि मे 38 दशकम् आनन्दरूप भगवन् ऐतेऽवतारेः प्राप्ते प्रदीप्त भवदङ्गनिरीह्यमाणैः कान्तिव्रजैरिव घनाघन मण्डलेध्याम् आवृण्वती विरुरुचे किल वर्षवेला आशासु शीतलतरासु पयोदतोयैः आशासिताप्ति विवशेषु च सज्जनेषु नैषाकरोदयविधौ निशि मध्यमायां क्लेशापहः त्रिजगतां त्वम् इहाविरासेः बाल्यस्पृशापि वपुषा ददुषा विभूतिः उद्यत्किरीटकटकाङ्गदहारभासा शङ्खारिवारिजगता परिभासितेन मेघासितेन परिलेसित सूतिगेः वक्षस्थली सुखनिलीन विलासि लक्ष्मीः मन्दाक्ष लक्षितकटाक्ष विमोक्षभेदैः त्वन्मन्दिरस्य कलकंस कृताम् अलक्ष्मीम् उन्मार्जयन् इव विरेजित वासुदेव शौरिस्तु धीरमुनिमण्डलचेतसो अपि दूरस्थितं वपुरुदीक्ष्य निजेक्षणाभ्याम् आनन्दबाष्प पुलकोद्गम गद्गदाद्रः तुष्टाव दृष्टि मकरन्दरसंभवन्तम् देवप्रसीद परपूरुषतापवल्लीः निर्लूनिदात्र समनेत्र कलाविलास्य केतान् अपाकुरु कृपा गुरुभिः कटाक्षैः इत्यादितेन मुदितेन चिरं नुतो भूः मात्रा च नेत्र सलिलास्तृत गात्रवल्याः स्तोत्रैरभिष्टुतगुणः करुणालयः त्वं प्राचीनजन्मयुगलं प्रतिबोध्यताभ्यां मातुर्गिरा ददितमानुष बालवेषम् त्वत्प्रेरितस्तदनुनन्द तनूजया तेः व्यत्यासमारचयितुं स हि शूरसूनुः त्वां हस्तयोरधृत चित विधार्यमार्यैः अम्भोरुहस्थ कलहंस किशोररम्यम् जाता तदा पशुपसद्मनि योगनिद्राः
निद्राविमुद्रितमथाकृतपौरलोकं त्वत्प्रेरणात् किमिव चित्रम् आचेतनैः यत् द्वारैः स्वयं व्यघटि सङ्घटितैः सुगाढम् शेषेण भूरि फणवारितवारिणा अथः स्वैरं प्रदर्शितपथो मणिदीपितेन त्वां धारयन् स खलु धन्यतमः प्रतस्थे सोऽयं त्वम् ईश मम नाशय रोगवेगा।